नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। यदविद्याविलासेन भूतभौतिकसृष्टयः तमनन्तरं सच्चिदानन्दं उत्तरं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। सद्यः इदानीं किं सञ्जातम् उपासना विषये विचारः इदानीं चलति। तत्र प्रतीकोपासनेषु ब्रह्मदृष्टिः एव प्रतीकेषु आदित्यादिषु कर्तव्या, यतः उत्कर्षात् ब्रह्मणः इति तत्र प्रतिपादितं पूर्वस्मिन् अधिकरणे। इदानीम् अङ्गावबद्धोपासना विषये कश्चन विचारः। अत्र चिन्तितं खलु इदानीं ब्रह्मणः उत्कृष्टत्वात् ब्रह्मदृष्टिरेव आदित्यादिषु कर्तव्या। तद्वत् अङ्गावबद्धोपासनेषु संशयः। अङ्गावबद्धोपासनं नाम किमिति प्रथमतः किञ्चित् आलोचयामः। इदानीं क्रतुः भवति खलु, इदानीं सोमयागः इति एकः क्रतुः, तत्र क्रतौ अङ्गजातं वर्तते। तत्र पात्रविशेषाः, होमाः अथवा सृवादिकं तत्र दर्वी इत्यादिकं वदन्ति, जुहुः उपभृत् इति, तत्सर्वम् अङ्गजातं। तद्वत् यागे उद्गीथः इति अङ्गं किञ्चित् वर्तते। उद्गीथो नाम अन्यत् किमपि नास्ति। इदानीं तत्र भागत्रयं प्रधानतः यागे भवति, कदाचित् श्रुतमिति मन्ये। यागे अध्वर्युः इति कश्चन भवति। अध्वर्युः किं करोति? प्रक्रियां सर्वं करोति। तदनन्तरं होता इति कश्चन भवति, होतृगणः इति। तत्र अध्वर्युगणः, होतृगणः, उद्गातृगणः इति गणत्रयं भवति प्राधान्येन। अनन्तरं ब्रह्मा इति कश्चन भवतु। प्राधान्येन यागे गणत्रयं भवति, उद्गातृगणः, अध्वर्युगणः एवं होतृगणः इति। अध्वर्युगणः इत्युक्तौ तत्र प्रक्रिया सर्वा भवति खलु, तां सर्वां प्रक्रियां यः करोति सः अध्वर्युः, तदीयः गणः अध्वर्युगणः। एवं तत्र होमार्थं ये ऋङ्मन्त्राः सन्ति, तत्र देवताह्वानार्थं, तत्र देवताह्वानार्थं ऋङ्मन्त्रप्रयोगं यः करोति सः होता इति। तदीयः गणः होतृगणः इति भवति। इदानीं देवाः आगच्छन्ति, देवताह्वानं भवति, तेषां हवनादिकं सर्वं सम्भवति। हवनाद्यनन्तरं तेषां तुष्टिः अपेक्षते। सामगानेन आहूताः देवताः तुष्यन्ति। अतः सामगानं देवतातुष्ट्यर्थं यः करोति सः उद्गाता इति। तदीयः गणः उद्गातृगणः इति। तत्र उद्गातृगणे नाम सामगानं कुर्वन्ति ते सर्वेपि मिलित्वा। तत्र साम नाम एकस्य मन्त्रस्य गानात्मकः कश्चन भागः भवतु, साम इति तस्य नाम। साम्नि प्रथमः कश्चन भागः भवति,
तस्य नाम उद्गीथः इति। उद्गीथो नाम यागे गीयमान साम्नि यः आदिमः भागः वर्तते तस्य भागस्य उद्गीथः इति नाम। अवगतं खलु? नावगतं चेत् इतोपि किञ्चित् वदामि। उद्गीथः इति किमिति ज्ञातं खलु? यागे सामगानं कुर्वन्ति खलु, तत्र साम्नि कश्चन भागः भवति। प्रथमः कश्चन भागः साम्नि एकः भागः, सः भागः उद्गीथः इत्युच्यते। अवगतम्? उद्गीथो नाम कः इति? आचार्य। भवतु। इदानीम् अत्र उद्गीथे आदित्यदृष्टिः कर्तव्या इति उपासनाविधिर्वर्तते। उद्गीथे ओङ्कारदृष्टिः, उद्गीथे आदित्यदृष्टिः इति तथा उपासनादिकं तत्र सन्ति। भवतु। इदानीम् अत्र संशयं नाम यदा उद्गानं करोति, उद्गीतभागं यदा सः वदति तदा तस्मिन् उद्गीते भागे उपासना कर्तव्या, आदित्यादि उपासना कर्तव्या इति तत्र उपासना विधानं। तदा अस्य नाम किं भवति? अङ्गावबद्धोपासनम् इति। यतः उद्गीतः इति क्रतोः अङ्गं, क्रतोः अङ्गभूते उद्गीते या उपासना क्रियते सा उपासना अङ्गावबद्धोपासना इत्युच्यते। अवबद्ध इत्युक्तौ सम्बद्धा इति। क्रत्वङ्गसम्बद्धा उपासना अङ्गावबद्धोपासना इत्युच्यते। अनेन उपासनेन अनया उपासनया किं भवति? क्रतोः प्राबल्यं भवति, नाम क्रतुः अधिकफलदं भवति। अथवा भिन्न भिन्न फलान्यपि तत्र क्वचित् श्रूयन्ते। क्रतोः फलमन्यत्, अङ्गावबद्धोपासनायाश्च फलम् अन्यत् इति पृथक् पृथक् फलं वर्तते। भवतु। अत्र संशयः। इदानीं पूर्वोक्तवत् कुत्र कस्य दृष्टिः कर्तव्या इति। उद्गीथे आदित्यदृष्टिः कर्तव्या वा, आदित्ये उद्गीतदृष्टिः कर्तव्या वा इति। तत्र संशयादिकं सर्वं यथा तथम् अत्र पठित्वा अवगच्छामः। तत्र पश्यन्तु, षष्ठम् अधिकरणं, षष्ठमेव वा? आदित्यादिमतयश्चाङ्ग उपपत्तेः इति। य एवासौ तपति तमुद्गीतम् उपासीत, लोकेषु पञ्चविधं साम उपासीत, वाचि सप्तविधं सामोपासीत, इयमेवर्गग्निः साम इत्येवमादिषु अङ्गावबद्धोपासनेषु संशयः। पश्यतु तत्र य एवासौ तपति, असौ यः तपति सूर्यः तम् उद्गीतम् उपासीत। सम्यक्। यः तपति आकाशे तम् आदित्यम् उद्गीतम् उपासीत। एवं लोकेषु पञ्चविधं सामोपासीत इति बहुत्र एतादृश उपासना विधानमेव। पूर्वोक्तरीत्या अत्र आदित्यम् उद्गीतम् उपासीत इति सामानाधिकरण्यं श्रूयते। सामानाधिकरण्यं च उपासनारीत्या एव वक्तव्यं, नाम दृष्टिपरिकल्पनाया एव वक्तव्यम्, अन्यथा न सम्भवति इति कृत्वा आदित्ये उद्गीतदृष्टिर्वा उद्गीते आदित्यदृष्टिर्वा इति संशयः। पश्यतु। इत्येवमादिषु अङ्गावबद्धोपासनेषु संशयः। किम् आदित्यादिषु उद्गीतादिदृष्टयः विधीयन्ते, किं वा उद्गीतादिष्वेव आदित्यादिदृष्टयः इति। तत्र अनियमः नियमकारणाभावादिति प्राप्तम्। प्रथमतः अत्र पश्यतु, एकमेव वाक्यं स्वीकरोतु। आदिमं वाक्यं य एवासौ तपति तमुद्गीतम् उपासीत। यः तपति तम् उद्गीतम् उपासीत, तम् आदित्यम् उद्गीतम् उपासीत इत्यत्र आदित्यः उत्कृष्टो वा उद्गीतः उत्कृष्टो वा इत्युक्तौ तत्र विनिगमं किमपि नास्ति। ब्रह्म चेत् सर्वकारणत्वात् सर्वोपादानत्वात् ब्रह्मैव उत्कृष्टम्, अतः उत्कृष्टस्य ब्रह्मणः दृष्टिः निकृष्टे आदित्यादिषु आदित्यादौ निकृष्टे कर्तव्या इति ब्रह्मदृष्टिरुत्कर्षादिति सूत्रेण उक्तं। तत्र नियमः तथा वर्तते। प्रकृते उत्कर्षादिकं किमपि नास्ति, सर्वमपि ब्रह्मविकारजातम्। आदित्योऽपि ब्रह्मविकारः, उद्गीतोऽपि ब्रह्मविकार एव। एवञ्च अत्र आदित्यब्रह्मणोरिव किञ्चित् तारतम्यं नास्ति।
येन उत्कर्षदृष्टिः निकृष्टे कर्तव्या इति पूर्वोक्त अधिकरणन्यायः सम्भवति। प्रकृते तु तन्न सम्भवति। अतः अत्र संशयः आगतः। अनियमः नियमकारणस्य अभावात् इति तत्र प्रथमतः संशयः। पश्यतु, किम् आदित्यादिषु उद्गीतादिदृष्टयः विधीयन्ते किं वा उद्गीतादिष्वेव आदित्यादिदृष्टयः इति। अत्र अनियमः नियमकारणाभावात् नियमकारणस्य अभावात् इति प्राप्तम् इति पूर्वपक्षः प्राप्तः। न हि अत्र ब्रह्मणः इव कस्यचित् उत्कर्षविशेषः अवधार्यते। यथा आदित्यो ब्रह्मेत्यादेशः इत्यत्र ब्रह्मणः उत्कर्षविशेषः यथा अवगम्यते तथा प्रकृते कस्यचित् उत्कर्षविशेषः नावगम्यते, न अवधार्यते। ब्रह्म हि समस्तजगत्कारणत्वात् अपहतपाप्मत्वादिगुणयोगाच्च आदित्यादिभ्यः उत्कृष्टम् इति शक्यम् अवधारयितुम्। आदित्यो ब्रह्मेत्यादेशः इत्यत्र ब्रह्मणः उत्कर्षः ज्ञातुं शक्यते अपहतपाप्मत्वात् गुणवत्वात् सर्वकारणत्वाच्च। न तु आदित्य उद्गीतादीनां विकारत्वाविशेषात् किञ्चित् उत्कर्षावधारणे कारणमस्ति। इदानीम् अत्र सर्वस्यापि ब्रह्मविकारत्वं समानं। ब्रह्मविकारत्वसाम्ये सति कस्य उत्कर्षः वक्तुं शक्यते? अथवा नियमेनैव उद्गीतमतयः आदित्यादिषु अध्यस्येरन्। कस्मात्? कर्मात्मकत्वात् उद्गीतादीनां कर्मणश्च फलप्राप्तिसिद्धेः। उद्गीतादिमतिभिः उपास्यमानाः आदित्यादयः कर्मात्मकाः सन्तः फलहेतवः भविष्यन्ति। भवतु, इदानीं किं सञ्जातम्? अनियमः इति पूर्वम् उक्तं नियमकारणस्य अभावात्। भवतु, इदानीं नियमः क्रियते। कः नियमः इत्युक्तौ आदित्यादिषु उद्गीतदृष्टिः कर्तव्या इति। कुतः आदित्ये उद्गीतदृष्टिः? आदित्यदृष्टिः उद्गीते कुतः न कर्तव्या इत्युक्तौ इदानीं उद्गीतो नाम कर्माङ्गभूतः। कर्माङ्गभूतत्वात् कर्मात्मकः। कर्मात्मकस्य उद्गीतस्य दृष्टिः यदि आदित्ये क्रियते तर्हि आदित्योऽपि कर्मात्मकः भवति, कर्माङ्गभूतः। उद्गीतस्य कर्माङ्गत्वात् तद्दृष्टिः आदित्ये यदि क्रियते तर्हि आदित्योऽपि दृष्टिद्वारा कर्माङ्गभूतः भवति। कर्माङ्गभूतत्वात् फलजनको भविष्यति। यतः कर्मणः एव फलजनकत्वं प्रसिद्धम्। इदानीम् आदित्यः स्वतः कर्मात्मको नास्ति। अतः कर्माङ्गभूतः सन् आदित्यः अत्र फलं यच्छति। अतः आदित्ये उद्गीतदृष्टिः कर्तव्या इति तत्र पूर्वपक्षः सञ्जातः। इतोपि वदन्ति उद्गीतादिमतिभिः उपास्यमानाः आदित्यादयः कर्मात्मकाः सन्तः फलहेतवो भविष्यन्ति। तथा च इयमेव गग्निः साम इत्यत्र तदेतदेतस्यां विच्यध्यूढं साम इति ऋक्शब्देन पृथिवीं निर्दिशति, सामशब्देन अग्निं। तच्च पृथिव्यज्ञोः ऋक्सामदृष्टिचिकीर्षायाम् अवकल्पते। न ऋक्सामयोः पृथिव्यग्निदृष्टिचिकीर्षायाम्। भवतु, तत्र उपासनाप्रकरणे एव अयं मन्त्रः वर्तते। इयमेव गग्निः साम तदेतदेतस्यां ऋच्यध्यूढं साम इत्यत्र इयं ऋक् भवतु, तत्र इयम् इत्यनेन प्रत्यक्षसिद्धा पृथिवी उच्यते। इयमेव गग्निः साम इति मन्त्रः इति तत्र ब्राह्मणम्। इयमेव गग्निः साम इति ब्राह्मणे इयम् इति एतत् शब्देन प्रत्यक्षदृष्टा पृथिवी परामृश्यते। इयं पृथिवी ऋक्, साम तु अग्निः इति
पृथिव्यां ऋक्शब्दप्रयोगः, साम्नि अग्निशब्दप्रयोगश्च दृश्यते। सम्यक्। इयं पृथिवी अग्निः, इयमेव पृथिवी ऋक्, साम च अग्निः इति ऋक्सामशब्दप्रयोगः पृथिव्याम् अग्नौ च दृश्यते। सम्यक्। इदानीम् अत्र वदति, पश्यतु, ऋक्शब्देन पृथिवीं निर्दिशति, सामशब्देन अग्निं। तच्च पृथिव्यग्न्योः ऋक्सामदृष्टिचिकीर्षायाम् अवकल्पते, न ऋक्सामयोः पृथिव्यग्निदृष्टिचिकीर्षायाम्। इदानीम् अत्र किञ्चित् उदाहरणद्वारा पश्यामः। इदानीं कश्चन क्षत्ता वर्तते। गतपाठे अस्माभिः चिन्तितं खलु, क्षत्तरि राजदृष्टिः क्रियते। क्षत्तरि यदा राजदृष्टिः क्रियते तदा अयं क्षत्तारम् उद्दिश्य अयं राजा इति वक्तुं शक्यते। सम्यक्। नाम क्षत्तरि राजदृष्टौ क्रियमाणायाम् अयं राजा इति क्षत्तारम् उद्दिश्य वक्तुं शक्यते। तद्वैपरीत्येन सः राजा क्षत्ता इति तु वक्तुं न शक्यते खलु। पुनः इतोपि किञ्चित् वदामि। इदानीं सालग्रामं स्वीकरोतु। सालग्रामे विष्णुबुद्धिः क्रियते। सालग्रामे यदा विष्णुबुद्ध्या उपासनं क्रियते तर्हि सालग्रामं पश्यन्तः अयं विष्णुः इति सालग्रामम् उद्दिश्य अयं विष्णुः इति वक्तुं शक्यते। तद्वैपरीत्येन विष्णुः सालग्रामः इति तु वक्तुं न शक्यते खलु। विष्णुः सालग्रामः इति अस्माभिः न कथ्यते, तथा व्यवहारो नास्ति। सालग्रामम् उद्दिश्य अयं विष्णुः इत्येव कथ्यते। यतः सालग्रामे विष्णुबुद्धिः क्रियते। नाम यत्र यद्बुद्धिः क्रियते तत्र तद्वाचकशब्दप्रयोगोऽपि अस्माभिः व्यवह्रियते। एवञ्च प्रकृतेऽपि इदानीं ऋङ् मन्त्रे यदि पृथिवी दृष्टिः क्रियते तर्हि ऋक् पृथिवी इति वक्तव्यं। किन्तु अत्र वैपरीत्येन किमस्ति, इयं पृथिवी ऋक् इति वर्तते। नाम पृथिव्यां ऋक् शब्दप्रयोगः क्रियते। तर्हि किं कर्तव्यं, पृथिव्यामेव ऋग्दृष्ट्या उपासनम् इति चिन्तनीयं। नाम वेदभागस्य भौतिके पदार्थे चिन्तनम् अनुचिन्तनम् इत्येव अत्र अभिप्रेतं। यतः पृथिव्यां ऋक्शब्दप्रयोगः तत्र दृश्यते। इयमेव ऋक्, साम एव अग्निः। पृथिव्यां ऋक्शब्दप्रयोगः एवं अग्नौ सामशब्दप्रयोगः इति कदा अवकल्पते इत्युक्तौ ऋग्दृष्टिः पृथिव्याम् अग्निदृष्टिः साम्नि च यदि क्रियते तदा एव सम्भवति। एवञ्च तत् सामान्येन प्रकृतेऽपि किं कर्तव्यं, सामभागे उद्गीथे आदित्यदृष्टिः इति न वक्तव्यं। तद्वैपरीत्येन आदित्ये एव सामभागस्य उद्गीथस्य दृष्टिविधानम् इत्येव वक्तव्यम्। यथा पृथिव्यां ऋग्दृष्टिं कृत्वा इयं ऋक् इत्युच्यते, तद्वदेव सामभागस्य उद्गीथस्य दृष्टिः आदित्ये क्रियते इति। किञ्चित् इतस्ततः गच्छति। युक्तिः अत्र किञ्चित् गाढा वर्तते। नावगम्यते चेत् पृच्छतु, पुनः निरूपयिष्यामि एकवारम्। अयं विषयः अवगतः खलु? अग्रे गच्छामि। आचार्य अवगतम्। एवं रीत्या तच्च पृथिव्यज्ञोः ऋक्सामदृष्टिचिकीर्षायाम् अवकल्पते, न ऋक्साम्नोः पृथिव्यग्निदृष्टिचिकीर्षायाम्। क्षत्तरिः राजदृष्टिकरणात् राजशब्दः उपचर्यते, न राजनिक्षत्रुशब्दः। उदाहरणमपि द्रष्टव्यं। क्षत्तरि राजदृष्टिः क्रियते चेत् राजशब्दप्रयोगः क्षत्तरि क्रियते। तद्वैपरीत्येन राज्ञि क्षत्रुशब्दप्रयोगः न क्रियते। एवमेव प्रकृतेऽपि इति वदन्ति। अपि च लोकेषु पञ्चविधं सामोपासीत इति अधिकरणनिर्देशात् लोकेषु साम अध्यसितव्यं प्रतीयते। अत्र पश्यतु, लोकेषु पञ्चविधं साम उपासीत। पञ्चविधं साम किञ्चित् वर्तते, तत् साम लोकेषु उपासीत। लोकेषु इत्युक्तौ भौतिकेषु पदार्थेषु लोकेषु सप्तलोकाः ऊर्ध्वलोकाः सन्ति खलु।
तत्र पञ्चलोकाः गणिताः तेषु लोकेषु पञ्चविधसामोपासनं कर्तव्यम् इति उपासनाप्रकारः अन्यः वर्तते। अत्र अस्माभिः ज्ञातव्यं किम् इत्युक्तौ लोकेषु अधिकरणेषु साम उपासीत इत्यनेन सामदृष्टिः भौतिके पदार्थे क्रियते। नाम अङ्गजातस्य दृष्टिः भौतिकेषु पदार्थेषु अनङ्गेषु क्रियते इत्येव ज्ञातुं शक्यते। सम्यक्। एतद् गायत्रं प्राणेषु प्रोतम् इति च एतदेव दर्शयति। इदानीम् एतद् गायत्रं गायत्रसाम वर्तते। गायत्रसाम्नः प्राणेषु प्रोतं प्रोतम् इत्युक्तौ समर्पितं। गायत्रं साम कुत्र समर्पितं? प्राणेषु। पञ्चप्राणाः सन्ति खलु। एवञ्च अङ्गजातस्य कृत्वङ्गजातस्य सामभागस्य प्राणेषु अर्पितत्वं दर्शयति श्रुतिः। तेन अङ्गजातस्य अनङ्गजाते भौतिके पदार्थे दृष्ट्या उपासनम् इत्येव युक्तम्। प्रथमानिर्दिष्टेषु च आदित्यादिषु चरमनिर्दिष्टं ब्रह्म अध्यस्तम्। आदित्यो ब्रह्मेत्यादेशः इत्यादिषु प्रथमनिर्दिष्टाश्च पृथिव्यादयः, चरमनिर्दिष्टाश्च हिंकारादयः पृथिवी हिंकारः इत्यादि श्रुतिषु। अतः अनङ्गेषु आदित्यादिषु अङ्गमतिक्षेपः इत्येवं प्राप्ते ब्रूमः। भवतु पूर्वम् अस्माभिः पूर्वाधिकरणे एका युक्तिः चिन्तिता। का इत्युक्तौ आदित्यो ब्रह्मेत्यादेशः इत्यत्र प्रथमं यः शब्दः श्रूयते तस्य मुख्यार्थपरत्वं, द्वितीयं यः शब्दः श्रूयते तस्य दृष्टिपरत्वम् इति चिन्तितं। यथा आदित्यशब्दस्य आदित्यपरत्वं, ब्रह्मशब्दस्य ब्रह्मदृष्टिपरत्वम् इति। एवञ्च प्रकृतेऽपि पृथिवी हिंकारः इति वर्तते। पृथ्वी नाम भौतिकः पदार्थः अनङ्गभूतः। हिंकारो नाम अयमपि सामभागः। हिम् इति साम्नि एकः भागः। क्रतौ अङ्गभूतः। एवञ्च क्रतौ अङ्गभूतः हिंकारः अनन्तरं श्रूयते। अतः तस्य दृष्टिपरत्वं नाम हिंकारदृष्ट्या अस्य पृथिव्याः उपासनं। पृथिवी हिंकारः इत्यत्र पृथिवी हिंकारदृष्ट्या उपासनीया इत्येव खलु ज्ञायते। यथा आदित्यः ब्रह्मदृष्ट्या उपासनीयः इति पूर्वाधिकरणे उक्तं, तद्वत् पृथिवी हिंकारः इत्यत्रापि पृथिवी हिंकारदृष्ट्या उपासनीया इति अवगम्यते। एवञ्च अनङ्गजातेषु आदित्यादिषु अङ्गभूताः उद्गीतादयः मतिनिक्षेपेण उपास्यन्ते। नाम आदित्यादिषु अनङ्गभूतेषु अङ्गदृष्टेः अध्यासः। सम्यक् इति पूर्वपक्षः। सम्यक् अवगतः पूर्वपक्षः? आमाचार्य। आदित्यादिमतयः एव अङ्गेषु उद्गीतादिषु क्षिप्येरन् अभवत्। इदानीं सिद्धान्तः। सिद्धान्तः कः? आदित्यादिमतयः एव अङ्गेषु उद्गीतादिषु क्षिप्येरन्। वैपरीत्येन एव कर्तव्यं। नाम अङ्गे नाम कृत्वङ्गभूते उद्गीते आदित्यदृष्टिः कर्तव्या इत्येव। कुतः? उपपत्तेः। तदेव उक्तं खलु, आदित्यादिमतयश्च अङ्गे उपपत्तेः। सूत्रं पश्यतु। अङ्गे नाम कृत्वङ्गभूते उद्गीते आदित्यादिमतयः आदित्यादिदृष्टयः अध्यस्यन्ते। कुतः? उपपत्तेः। उपपत्तिः किम् इति पश्यामः। उपपद्यते हि एवम् अपूर्वसन्निकर्षात् आदित्यादिमतिभिः संस्क्रियमाणेषु उद्गीतादिषु कर्मसमृद्धिः भवतु। अङ्गावबद्धोपासनानां प्रयोजनं किम् इति पूर्वं चिन्तितं खलु अस्माभिः। किम् इत्युक्तौ कर्मसमृद्धिः इत्युक्तौ उत्कृष्टफलजनकत्वम्। इदानीं कर्मणः उत्कृष्टफलजनकत्वं कदा सम्भवति? कर्माङ्गेषु आदित्यादिदृष्टिविधानं यदि क्रियते तदा सम्भवति। एवञ्च तत्र भवति खलु, यथा व्रीहीन् प्रोक्षति इति विधिर्वर्तते। व्रीहीन् प्रोक्षति इति विधौ किं क्रियते इत्युक्तौ कर्माङ्गभूतव्रीहीणां प्रोक्षणेन संस्कारः क्रियते खलु। कर्माङ्गभूतव्रीहिषु
प्रोक्षणरूपसंस्कारः भवति। तादृशसंस्कारविशिष्टैः व्रीहिभिः पुरोडाशं कृत्वा होमः यदि क्रियते तर्हि अपूर्वं जनयिष्यति सः होमः इत्येव खलु तत्र रीतिः। एवमेव प्रकृति एवमेव प्रकृतेऽपि किं कर्तव्यम् इत्युक्तौ आदित्यादिदृष्ट्या कृत्वङ्गभूतस्य उद्गीतस्य यदि संस्कारः क्रियते, नाम कृत्वङ्गभूतस्य उद्गीतस्य आदित्यदृष्ट्या उपासनं नाम संस्काररूपं प्रोक्षणवत् संस्काररूपम् अतिशयः तत्र जायते। एतादृश अतिशयविशिष्ट उद्गीतद्वारा किं भवति, अयं यागः उत्कृष्टं फलं जनयिष्यति। उपासना न भवति चेत् सामान्यं फलं दास्यति। उपासना विशिष्ट उद्गीतसहितः अयं यागः उत्कृष्टं फलं जनयिष्यति, उत्कृष्टं फलं ददाति इति उपपद्यते। अनयोः साम्यम् अवगतं खलु। प्रोक्षणेन व्रीहिसंस्कारः इव उपासनेन उद्गीतसंस्कारः इति वत् बुद्धौ चिन्त्यते चेत् इदानीं किं कर्तव्यम्? यदि उद्गीतदृष्ट्या आदित्योपासना तर्हि कर्माङ्गस्य संस्कारो न भवति, अयम् अन्यस्य आदित्यस्य संस्कारः इति भवति। प्रकृतेनोपयुज्यते। तदेव पश्यतु अत्र, यदेव विद्यया करोति श्रद्धया उपनिषदा तदेव वीर्यवत्तरं भवति इति। यत् करोति नाम यागादिकं यत् करोति तत् विद्यया श्रद्धया उपनिषदा यदि करोति तर्हि वीर्यवत्तरं भवति, तत्कर्म वीर्यवत्तरं भवति इति मन्त्रस्य अयमर्थः। सोमादि यागं करोति खलु, यत् सोमादियागं करोति तद् यागं यदि श्रद्धया उपनिषदा विद्या नाम उपासनया श्रद्धया यदि करोति तर्हि तत् वीर्यवत्तरं भवति। किं वीर्यवत्तरं भवति इत्युक्तौ यागः वीर्यवान् भवति, पूर्वापेक्षया वीर्यवत्तरः भवति अयं यागः। सम्यक्। वीर्यवत्तरत्वं पृच्छतु। उपनिषदा इत्युक्ते उपनिषदा इत्युक्ते विद्यया इत्यस्यैव उपनिषदा इति, नाम उपनिषदुक्तया विद्यया औपनिषद उपासनया इत्यर्थः। उपनिषत् नाम वस्तुतया ब्रह्मज्ञानम् एव उपनिषत् शब्देन कथ्यते, किन्तु परम्परया उपनिषत् भागः मन्त्रभागः वर्तते खलु, मन्त्रभागस्य उपनिषद् इति नाम आगतं, सर्वत्र भाष्ये इदम् आगच्छति। प्रकृते अयम् उपनिषत् शब्दः उपासनापरः, विद्यया इति वर्तते खलु, विद्यापरः उपनिषत् शब्दः। एवञ्च उपनिषदा विद्यया उपनिषत् प्रोक्तया विद्यया श्रद्धया च यदि करोति इति अर्थः। अवगतम्? आमाचार्य। श्रद्धयोपनिषदा तदेव वीर्यवत्तरं भवति, तदा अयं यागः वीर्यवत्तरः भवति। इदं कर्म वीर्यवत्तरं भवति। अस्ति इत्यादिषु। एवञ्च तेष्वपि अधिकृताधिकारात् प्रकृतापूर्वसन्निकर्षेणैव फलकल्पना युक्ता गोदोहनादि नियमवत् भवतु। इदानीं अत्र गोदोहनमन्त्रः कश्चन वर्तते। भवतु, इदानीं मन्त्रं न स्मरामि, तत्र भावं वदामि। अत्र नास्ति। भवतु, इदानीं मन्त्रं न स्मरामि, पुनः वदामि। तत्र किं भवति, तत्र कश्चन यागः वर्तते, वाजपेययागो वा कश्चन यागः। तत्र गोदोहनम् इति भवति। गोदोहः इत्युक्तौ, दोहनम् इत्युक्तौ पात्रविशेषः भवति खलु। तत्र दोहनकाले यः पात्रविशेषः भवति तस्य पात्रविशेषस्यापि गोदोहनम् इत्युच्यते। एवञ्च तस्य गोदोहनस्य किञ्चित्
प्रणयनम् इति प्रणयनमन्त्रः कश्चन वर्तते। तादृशप्रणयनमन्त्रद्वारा यदि गोदोहनस्य उद्धारः क्रियते तदा अतिरिक्तं किञ्चित् फलं लभ्यते। इदानीं यागस्य किञ्चित् फलम् आगच्छति। तस्मिन् यागे गोदोहने क्रियमाणे पात्रविशेषस्य प्रणयनं यदि मन्त्रपूर्वकं क्रियते तर्हि इतोपि उत्कृष्टं फलं लभ्यते इति तत्र कश्चन विधिर्वर्तते। इदानीम् अत्र किं भवति, मन्त्रयुक्तगोदोहनद्वारा अयं यागः एव तत् फलं दास्यति। नूतनं यागव्यतिरिक्ततया तत् फलान्तरं किमपि न दास्यति। अयमेव यागः स्वं फलं दास्यन् फलान्तरमपि दास्यति इति कल्पना युक्ता। एवं प्रकृतेऽपि आदित्यादि दृष्ट्या उद्गीथोपासने क्रियमाणे अयं यागः स्वं फलं दास्यन् उपासनाफलमपि दास्यति इति गोदोहनन्यायतुल्यता अत्र आगच्छति इति वदन्ति। तत्र मीमांसकैः यत् चिन्तितं तत् साम्यमत्र आगच्छति इति गोदोहनादिनियमवत् इति। एवञ्च फलात्मकत्वाच्च आदित्यादीनां उद्गीतादिभ्यः कर्मात्मकेभ्यः उत्कर्षोपपत्तिः आदित्यादिप्राप्तिलक्षणं हि कर्मफलं शिष्यते श्रुतिषु। एतावत्पर्यन्तम् अवगतं खलु? नाम कर्माङ्गभूते आचार्य, पृच्छतु। अत्र गोदोहननियमस्य कथम् उपयोगः? गोदोहनं नाम तत्र मन्त्रः विस्मृतः। इदं वदामि, नाम तत्र गोदोहनं नाम पात्रविशेषः इत्युक्तं खलु? आम्। पात्रविशेषस्य उद्धारकाले कश्चन मन्त्रप्रयोगः उक्तः। तदीयमन्त्रप्रयोगेण किञ्चित् अधिकं फलम् आगच्छति। इदानीं तत्र विचारः कृतः। तत्र तस्य गोदोहनस्य पृथक् फलजनकत्वं वर्तते वा, अथवा यागाङ्गभूतत्वात्, गोदोहनस्य यागाङ्गभूतत्वात् अयमेव यागः फलं दास्यति वा इति तत्र विचारं कृत्वा यः प्रकृतः यागः वर्तते सः यागः स्वतः स्वं फलं दास्यति। यदि गोदोहनकाले नाम पात्रोद्धारकाले अयं मन्त्रः यदि प्रयुक्तः तर्हि तत् मन्त्रप्रयुक्तं फलान्तरमपि दास्यति अयं यागः, प्रकृतः यागः। अवगतम्? आम्। नाम गोदोहनस्य पृथक्तया फलजनकत्वं नास्ति, प्रकृतयागस्यैव फलजनकत्वं तत्र। एवमेव प्रकृते इदानीं सोमयागे उद्गीत उपासना कृता। उद्गीतोपासना नाम सोमयागाङ्गभूते उद्गीते आदित्यदृष्टिः कृता। इदानीं उद्गीते आदित्योपासनया पृथक् फलं किञ्चित् वक्तव्यं, किन्तु उपासनाफलं पृथक् भविष्यति इति मास्तु। प्रकृतयागस्य सोमयागस्य यत् फलं भविष्यति तत् फलेन सह अयमेव यागः उपासनाफलमपि दास्यति गोदोहनवत्। गोदोहनस्थले यथा प्रकृतयागः एव गोदोहनप्रयुक्तफलमपि दास्यति, एवं प्रकृतेऽपि उपासनाप्रयुक्तफलं प्रकृतयागः एव दास्यति इति तत्र प्राथमिकनिर्णयः। एवं वक्तव्यं चेत् अंगे आदित्यदृष्ट्या उपासनं कर्तव्यं। वैपरीत्येन आदित्ये अंगदृष्ट्या उपासनं चेत् प्रकृतयागेन सह सम्बन्धः अपगच्छति। आदित्यदृष्ट्या अंगस्य उपासनं चेत् अंगसंस्कारः भवति, संस्कृत अंगविशिष्टः यागः उत्कृष्टं फलं दास्यति इति युज्यते, युक्तिः अत्र आगच्छति। अतः गोदोहन नियम साम्यम् इति उक्तं प्रकृते। आमाम्, अवगतम्। गोदोहन नियमसाम फलात्मक। इदानीं पूर्वं चिन्तितं खलु तत्र अनियमः, यतः आदित्यो ब्रह्मा इत्यत्र ब्रह्मणः उत्कर्षात् ब्रह्मदृष्टिः आदित्ये कृता ब्रह्मदृष्टिः। प्रकृते तु कस्य उत्कर्षः इति नियमो नास्ति। आदित्यस्य उद्गीतस्य उभयोरपि ब्रह्मविकारत्वाविशेषात् उत्कर्षविशेषः कोऽपि कः उत्कर्षविशेषो नास्ति इति।
किन्तु तथा नास्ति। आदित्यः फलात्मकः, उद्गीतस्तु कर्मात्मकः। कर्मापेक्षया फलम् उत्कृष्टम्। इदानीं फलं फलमुद्दिश्यैव खलु कर्मणि प्रवर्तते पुरुषः। स्वर्गं दृष्ट्वा, नाम स्वर्गफलार्थं यागे प्रवर्तते पुरुषः। अतः यागापेक्षया यागफलं स्वर्गः उत्कृष्टो भवति। स्वर्गरूपं फलमेव उत्कृष्टं भवति। एवञ्च प्रकृते उपासनाफलं किमस्ति इत्युक्तौ आदित्यादिलोकप्राप्तिः। आदित्यलोकप्राप्तिर्नाम सत्यलोकप्राप्तिः इति तत्र वर्तते। केवलं कर्म यः करोति सः चन्द्रमण्डलं गच्छति, नाम स्वर्गलोकः अथवा पितृलोकः इति तस्य नाम। तत्र पुनरावृत्तिर्भवति। यः उपासनासहिततया कर्म करोति सः सूर्यलोकं नाम सत्यलोकं गच्छति उत्तरायणमार्गेण इति प्रसिद्धं खलु। पुनरावृत्तिरहितं लोकं गच्छति। एवञ्च अत्र आदित्यादयः ये सन्ति ते फलरूपाः, फलात्मकाः, यतः आदित्यप्राप्तिरेव तत्र फलम्। एवञ्च फलात्मकत्वात् आदित्यः उत्कृष्टः, कर्मात्मकत्वात् उत्कृष्टः उद्गीतः निकृष्टः। अतः उत्कृष्टस्य आदित्यस्य दृष्टिः निकृष्टे कर्मात्मके उद्गीते कर्तव्या इति अत्र एवमपि निर्धारयितुं शक्यते। पूर्वोक्तन्यायेनापि सम्भवति। किन्तु पूर्वोक्तन्याये पूर्वाधिकरणे उत्कर्षे स्पष्टता वर्तते। अत्र तु किञ्चित् तथा स्पष्टता नास्ति इति कृत्वा अत्र हेत्वन्तरत्वेनैव केवलम् इदम् उक्तम्। अयं मुख्यहेतुर्न भवति, हेत्वन्तरम् इदमपि। अभ्युच्चयः इति वदन्ति खलु, तत् भवतु। अपि च ओमित्येकाक्षरम् उद्गीतम् उपासीत खल्वेतस्यैव अक्षरस्य उपव्याख्यानं भवति इति च उद्गीतमेव उपास्यत्वेन उपक्रम्य आदित्यादिमतिः विदधति। इदानीं विधिवाक्यमेकम् आदाय विचारः अत्र कृतः। नाम कुत्र आदित्य य एवासौ तपति तमुद्गीतम् उपासीत इति। य एवासौ तपति तमुद्गीतम् उपासीत इति विधिवाक्यं। विधिवाक्यात् प्राक् उपक्रमे तत्र बहुविचारः जातः। तत्र उद्गीतो नाम कः इति तत्र विचार्य ओमित्येतदक्षरम् उद्गीतम् उपासीत इति। तत्र साम्नि एकः भागः उद्गीतः इत्युक्तं खलु। उद्गीतेऽपि अवयवाः भवन्ति। तत्र ओङ्कारः इति उद्गीतस्य प्रथमावयवभूतः, नाम साम्नि अवयवः उद्गीतः। उद्गीतेऽपि केचन अवयवाः सन्ति। तत्र प्रथमावयवः ओङ्कारः। सः ओङ्कारः उद्गीतः इत्युक्त्वा, नाम उद्गीतेऽपि ओङ्कारस्यैव स्वीकारः अत्र कर्तव्यः। तम् ओङ्कारं स्वीकृत्य उपासना अत्र आरब्धा। नाम उद्गीतावयवभूतस्य ओङ्कारस्य उपासना उपक्रान्ता वर्तते। तादृश उपासनायां य एवासौ तपति तमुद्गीतम् उपासीत इत्युक्तम्। एवञ्च ओङ्कारोपासनस्यैव प्रकृतत्वात् अत्रापि तमुद्गीतम् इत्यत्र उद्गीतस्यैव उपास्यत्वं वक्तव्यम्। उद्गीतस्य उपास्यत्वे उद्गीतः प्रतीको भवति। नाम उद्गीतो नाम उद्गीतावयवभूतः ओङ्कारः अत्र प्रतीकः। तस्मिन् प्रतीके आदित्यदृष्टिः कर्तव्या इत्येव खलु आगच्छति। प्रतीकस्य प्राधान्यं प्रतीकस्यैव उपास्यत्वम् इत्युक्तम्। तत्र आदित्यदृष्टिः कर्तव्या इत्येव फलति उपक्रमानुरोधात्। यतः ओङ्कारस्यैव उपासनम् उपक्रान्तं, तत्र ओङ्कारे आदित्यदृष्टिः अत्र विधित्सिता इति स्पष्टम् अवगन्तुं शक्यते इति अत्र युक्त्यन्तरं वदन्ति। अवगतं खलु? ओङ्कारस्यैव उपासना उपक्रान्ता इति कृत्वा तत्र ओङ्कारे आदित्यदृष्टिः क्रियते इत्येव वक्तव्यं। तदा ओङ्कारस्य उपास्यत्वं रक्षितं भवति, यत् उपक्रमे उक्तम्। अवगतम् इदम्? आचार्य। खल्वेतस्यैव अक्षरस्य उपव्याख्यानं भवति इति च उपक्रमे ओङ्कारस्य उद्गीतावयवस्य ओङ्कारस्यैव तत्र उपास्यत्वम्।
इदानीम् एतावत्पर्यन्तं युक्तिभिः स्वपक्षस्थापनं कृतम्। इदानीं पूर्वपक्षखण्डनं कर्तव्यं खलु। तत्र एवं वदन्ति, यत्तु उक्तम् उद्गीतादिमतिभिः उपास्यमानाः आदित्यादयः कर्मभूयं भूत्वा फलं करिष्यन्ति इति तदयुक्तम्। स्वयमेव उपासनस्य कर्मत्वात् फलवत्वोपपत्तेः। पूर्वमुक्तं किमिति? उद्गीतादयः कर्माङ्गभूताः, कर्माङ्गभूतत्वात् कर्मात्मकाः, अतः कर्मात्मक उद्गीत दृष्ट्या आदित्योपासना यदि क्रियते तर्हि आदित्योपि कर्मात्मकः सन् फलं यच्छति इति तत्र उक्तं खलु। तदयुक्तं। तत्र आदित्यस्य कर्मात्मकत्वं नापेक्षितं। कुतः इत्युक्तौ या उपासना अत्र क्रियते सा उपासना एव स्वतः कर्मात्मिका वर्तते। तत्र चतुर्थे सूत्रे आचार्यैरेव उक्तं खलु, उपासना मानसिकक्रिया इति। ज्ञानं नाम न मानसिकक्रिया, उपासना ध्यानमेव उपासना इति शब्दान्तरम्। एवञ्च ध्यानं नाम मानसिकी क्रिया इति चतुर्थे सूत्रे आचार्यैः प्रतिपादितं खलु। एवञ्च मानसक्रियारूपत्वात् साक्षात् उपासना एव फलं यच्छति। तत्र आदित्यस्य कर्मात्मकत्वं न वक्तव्यम्। अतः पूर्वपक्षस्य हेतुत्वेन यत् वर्तते तन्निराकृतम् अनेन। तदेव पश्यतु, यत्तु उक्तम् उद्गीतादिमतिभिः उपास्यमानाः आदित्यादयः कर्मभूयं भूत्वा फलं करिष्यन्ति इति तदयुक्तम्। स्वयमेव उपासनस्य कर्मत्वात् फलवत्वोपपत्तेः। स्वयं कर्म उपासनस्य स्वयं कर्मत्वात् फलवत्वम् उपपद्यते। आदित्यादि भावेनापि च दृश्यमानानाम् उद्गीतादीनां कर्मात्मकत्व अनपायात्। भवतु पूर्वपक्ष युक्तिरीत्या उपासनायाः कर्मत्वम् इत्यादिकं मास्तु। इदानीम् उद्गीतः कर्माङ्गभूतत्वात् कर्मात्मकः, तस्य आदित्यदृष्ट्या यदि उपासनं क्रियते तर्हि कर्मात्मकत्वं न भज्यते, कर्मात्मकत्वं तथैव तिष्ठति। एवञ्च आदित्यदृष्ट्या उपास्यमानः उद्गीतः कर्मात्मकः सन् फलं यच्छति इत्यत्रापि हानिर्नास्ति। अतः उद्गीतदृष्ट्या आदित्ये उपासना क्रियते चेदेव फलं भविष्यति इति नास्ति युक्तिः इत्यत्र नैव युक्तिरस्ति। आदित्यदृष्ट्या उद्गीतोपासनायामपि फलम् आगच्छति इति निरूपितम्। तदेतदेतस्यां उच्चच्छूडं सामा इति तु लाक्षणिकः एव पृथिव्यज्ञोः ऋक्साम शब्दप्रयोगः। लक्षणा च यथा सम्भवं सन्निकृष्टेन विप्रकृष्टेन वा स्वार्थसम्बन्धेन प्रवर्तते। भवतु पूर्वम् अन्या काचन युक्तिरुक्ता, इयमेव ऋक् इति। इयं पृथिवी ऋक् इति पृथिव्यां ऋक्शब्दप्रयोगात् अनङ्गभूतायां पृथिव्याम् अङ्गभूतस्य ऋग्वेदस्य दृष्टिः क्रियते इति। पृथिव्यां ऋग्दृष्टिः, अनङ्गे अङ्गदृष्टिः इति पूर्वं प्रतिपादितम्। तन्नास्ति। तत्र इयमेव ऋक् इति लाक्षणिकः प्रयोगः, नाम लक्षणावृत्त्या प्रयोगः क्रियते। इयं ऋक् इति लक्षणावृत्त्यां शक्यार्थसम्बन्धः अपेक्षते। इदानीं शक्यं ऋक्शब्दस्य शक्यं वर्तते ऋङ् मन्त्राः, छन्दोबद्धाः मन्त्राः। एवञ्च ऋक्पदवाच्य मन्त्राणां परम्परया उपासनद्वारा पृथिवी सम्बद्धा वर्तते। इदानीं पृथिवीदृष्ट्या ऋङ्मन्त्राणाम् उपासनेपि ऋग्दृष्ट्या पृथिव्याः उपासनेपि समानं वर्तते। दृष्टिद्वारा सम्बन्धः समानः। अवगतम्? इदानीं पृथिवीदृष्ट्या ऋग्वेदस्य पृथिवीदृष्ट्या ऋङ्मन्त्राणाम् उपासनायां उपासने क्रियमाणेपि पृथिवीदृष्ट्या ऋङ्मन्त्राणाम् उपासने क्रियमाणेपि अयम् उपासनारूपः सम्बन्धः ऋङ्मन्त्रपृथिव्योः वर्तते एव। अतः एतादृश सम्बन्धं
वाच्यार्थसम्बन्धमादाय लक्षणा तत्र कर्तुं शक्यते। इदं नवगतम्। हा हा वद। इदानीं पूर्वपक्षिणा किमुक्तम् इत्युक्तौ अनन्य पृथिव्यां अङ्गदृष्टिः। अनङ्गे अङ्गदृष्टिः कथं सम्भवति इत्युक्तौ पृथिव्यां ऋक्शब्दप्रयोगः वर्तते। पृथिव्यां ऋक्शब्दप्रयोगः तदा एव सम्भवति यदा पृथिव्यां ऋग्दृष्टिः क्रियते। यथा क्षत्तरी राजदृष्टिः क्रियते तदा अयं राजा इति क्षत्तारम् उद्दिश्य वक्तुं शक्यते। तद्वत् पृथिव्यां ऋग्दृष्टिः क्रियते चेदेव पृथिव्यां ऋक्शब्दप्रयोगः सम्भवति इति अनङ्गे अङ्गदृष्टिः इत्यत्र पूर्वपक्षिणाम् अभिप्रायः तत्र प्रकटितः एवम्। अयम् अवगतः अयं विषयः? आचार्य। इदानीं तत्र सिद्धान्तिभिः खण्डनम् एवं क्रियते। अत्र लक्षणाप्रयोगः लाक्षणिकः अयं प्रयोगः। लक्षणा कदा क्रियते? लक्षणा कदा सम्भवति? लक्षणा नाम का इत्युक्तौ शक्यसम्बन्धो लक्षणा खलु। शक्यार्थसम्बन्धः भवति चेत् लक्षणा। इदानीं ऋक्पदस्य शक्यं किं? मन्त्रभागः। तत्सम्बन्धः पृथिव्यां वक्तव्यं खलु, तदा लक्षणा सम्भवति। इदानीं पृथिवीदृष्ट्या ऋङ्मन्त्राणाम् उपासना क्रियते चेदपि दृष्टिद्वारकः सम्बन्धः ऋङ्मन्त्रपृथिव्योः वर्तते, सम्भवति खलु। पृथिवीदृष्ट्या ऋङ्मन्त्राणाम् उपासना क्रियते चेदपि अयं दृष्टिद्वारकः सम्बन्धः वर्तते वर्तते खलु ऋङ्मन्त्राणां पृथिव्याश्च। एवञ्च एतादृश शक्यसम्बन्धमादाय ऋक्शब्दप्रयोगः कृतः तत्र। अतः पृथिव्यां ऋक्शब्दप्रयोगः दृष्टौ नियामको न भवति। नाम ऋग्दृष्टिः पृथिव्यां कर्तव्या इत्यत्र तत्र ऋक्पदप्रयोगः पृथिव्यां न नियामको भवति। वैपरीत्येन लक्षणा स्वीक्रियते। कुतः लक्षणा इत्युक्तौ तत्र स्वारस्यमस्ति। तत्र उपनिषदः तत्र अर्थकथनवेलायाम् उपासनाकथनवेलायां तथा अस्ति। इयं पृथिवी एव ऋक् सामैव नाम अयम् अभिप्रायः तत्र वर्तते। यथा पृथिवीम् अधिरुह्य अग्निर्भवति एवमेव ऋचम् आधारीकृत्य साम भवति। साम इत्युक्तौ गानात्मकः। गानं केवलं गानं न सम्भवति खलु, किञ्चित् लिरिक्स् अपेक्षते गानार्थं। लिरिक्स् किमस्ति इत्युक्तौ ऋङ्मन्त्राः एव तत्र साहित्यत्वेन वर्तन्ते। अतः यथा पृथिवीम् अधिकृत्य अग्निः भवति तद्वदेव ऋङ्मन्त्रान् अधिकृत्य साम भवति इति तत्र विवक्षितं वर्तते। तत्र विवक्षा तथा वर्तते। अत्र एतादृशः तत्र तात्पर्यम् अवगतं खलु। पृथिव्याम् अग्निः यथा तिष्ठति तद्वत् ऋचम् आधारीकृत्य साम भवति इति वक्तव्यं तत्र। तदर्थं ऋक्शब्दः लक्षणया पृथिव्यां प्रयुक्तः, सामशब्दोऽपि लक्षणया अग्नौ प्रयुक्तः। सम्यक्। एतादृशलक्षणार्थं तत्र अनङ्गे अङ्गदृष्टिः इत्याद्यपेक्षा नास्ति। अनङ्गे अङ्गदृष्टौ अयं प्रयोगः नियामको न भविष्यति इति प्रकृते। सः लक्षणारूपः प्रयोगः प्रकारान्तरेणापि सम्भवति। कथञ्चित् शक्यसम्बन्धः अपेक्षते, उपासनाद्वारा शक्यसम्बन्धः वक्तुं शक्यते। यद्यपि तत्र उपासना वर्तते, तादृश उपासनाद्वारकः शक्यसम्बन्धः भवतु। लक्षणा च यथासम्भवं सन्निकृष्टेन विप्रकृष्टेन वा स्वार्थसम्बन्धेन प्रवर्तते। तत्र यद्यपि ऋक्सामयोः पृथिव्यग्निदृष्टिचिकीर्षा तथापि प्रसिद्धयोः ऋक्सामयोः भेदेन अनुकीर्तनात् पृथिव्यग्न्योश्च सन्निधानात् तयोरेव एष ऋक्सामशब्दप्रयोगः ऋक्सामसम्बन्धात् इति निश्चीयते।
भवतु तत्र पश्यतु इयमेव ऋक् अग्निः साम इति वर्तते। तत्र ऋक्शब्दस्य सन्निधाने एव पृथिवी वर्तते। इयम् इति सर्वनामनिर्दिष्टा पृथिवी वर्तते। तथैव अग्निः साम इत्यत्र सामशब्दसन्निधाने एव तत्र अग्निशब्दोऽपि वर्तते। एवञ्च तादृश सान्निध्यादपि लक्षणा कर्तुं शक्यते। तदेव पश्यतु यथासम्भवं सन्निकृष्टेन विप्रकृष्टेन वा स्वार्थसम्बन्धेन प्रवर्तते लक्षण। तत्र यद्यपि ऋक्सामयोः पृथिव्यग्निदृष्टिचिकीर्षा वर्तते, तथापि प्रसिद्धयोः ऋक्सामयोः भेदेन अनुकीर्तनात् पृथिव्यज्ञोश्च सन्निधानात् तयोरेव एष ऋक्सामशब्दप्रयोगः ऋक्सामसम्बन्धादिति निश्चीयते। तत्र मध्ये उपासना प्रवेशः अपि नापेक्षते। पदसान्निध्यादपि अत्र लक्षणा कर्तुं शक्यते इति तत्र वदन्ति। क्षत्रुशब्दोऽपि हि कुतश्चित् कारणात् राजानम् उपसर्पन् न निवारयितुं पार्यते। इदानीं कदाचित् दृष्टिं त्यजामः, क्षत्तरि राजदृष्टिः क्रियते, अतः क्षत्तारम् उद्दिश्य अयं राजा इति तदा कीर्तनं क्रियते भवतु नाम। कदाचित् कश्चन राजराजः अस्ति, इदानीं परमेश्वरः अस्ति। परमेश्वरं बुद्धौ संस्थाप्य एते राजानः क्षत्रुसदृशाः, अयं क्षत्ता एव अयं राजा, चक्रवर्तिरपि अयं क्षत्तैव इति यदि वदामः तर्हि राज्ञी अयं क्षत्रुशब्दः कथम् आगतः? लक्षणया आगतः। तत्र दृष्ट्यपेक्षा नास्ति। अवगतं? तत्र दृष्ट्यपेक्षा कोऽपि नास्ति। तत्र तथा पदप्रयोगः कदाचित् कर्तुं शक्यते। तदेव वदन्ति, कथञ्चित् उपसर्पमानः शत्रुशब्दोऽपि हि कुतश्चित् कारणात् राजानम् उपसर्पन् न निवारयितुं पार्यते खलु। तत्र दृष्टिः नियामिका न भवति। एवमेव अत्र अङ्गजाते ऋगादिषु पृथिव्यादि दृष्टौ क्रियमाणायामपि पृथिव्यां ऋक्शब्दप्रयोगः उपपद्यते इति अभिप्रायः। इयमेव ऋक् इति च यथा अक्षरन्यासं ऋचः एव पृथिवीत्वम् अवधारयति। समयः अस्ति वा? इतोपि निमेषचतुष्टयमस्ति खलु, पश्यामि। इति च यथाक्षरन्यासं ऋचः एव पृथिवीत्वम् अवधारयति। पृथिव्याः हि ऋक्त्वे अवधार्यमाणे इयमेव ऋक् इत्येव अक्षरन्यासः स्यात्। भवतु। अत्र इयमेव ऋक् इति वर्तते, इयं ऋगेव इति नास्ति। इयमेव इत्युक्तौ पृथिवी एव ऋक् इति अक्षरन्यासेन अस्माभिः किम् अवगन्तुं शक्यते? इदानीम् अयमेव गुरुः इत्युक्तौ यं दर्शयित्वा गुरुः इति वदन्ति, तस्य गुरुः इति नाम आगच्छति खलु। तद्वत् इयं पृथिवी एव ऋक् इत्युक्तौ ऋक्शब्दस्य पृथिवीवाचकत्वम् इत्यवगम्यते। यथाक्षरन्यासम् अवगम्यते। पृच्छतु। सम्यक् इति तत्र अक्षरन्यासादेव अवगम्यते इयमेव ऋक् इति। अतः तत्र दृष्टेः अपेक्षा कापि नास्ति। तत्र यथाक्षरन्यासम् अवगम्यते ऋक्शब्दस्य पृथिव्यर्थकत्वम् इति। तदनुरोधेन सामशब्दस्य अग्निवाचकत्वं तत्र अनन्तरं निर्धार्यते। अन्यथा इयमेव ऋक् इत्यनुक्त्वा इयं ऋगेव इति स्यात्। तदा कदाचित् वैपरीत्येन पृथिवीशब्दस्यैव ऋग्वाचकत्वं स्यात्, किन्तु प्रकृते तथा नास्ति। इयमेव ऋक् इति वर्तते। इयमेव ऋक् य एवं विद्वान् सामगायति इति च
अंगाश्रयमेव विज्ञानम् उपसंहरति न पृथिव्याद्याश्रयम्। अनन्तरं तत्र उपसंहारे पश्यतु, य एवं विद्वान् सामगायति, यः एवं विजानन् सामगायति इति। तत्र उपक्रमे अस्माभिः चिन्तितं अङ्गस्यैव उपासना तत्र उपक्रान्ता इति। उपसंहारेऽपि यः एवं विद्वान्, विद्वान् इत्युक्तौ उपासनां कुर्वन् इति चिन्तयतु। तत्र विद्वत् शब्दस्य ज्ञानमर्थः ज्ञानशब्द ज्ञान ज्ञानार्थकानां शब्दानाम् उपासनार्थकत्वमपि वर्तते। एवञ्च य एवं विद्वान्, य एवं विजानन्, य एवम् उपासनां कुर्वन् सामगायति इति। सामगानवेलायां साम्नि दृष्ट्यन्तरविधानमिति स्पष्टम् अवगम्यते तत्र। एवं विद्वान् सामगायति इति यद् अत्र सप्तमी निर्देशादिकम् इतोपि तत्र खण्डनीयम्। इदानीं समयः जातः खलु, भवतु अत्र स्थापयामः। अस्तु महोदय, नमो नमः महोदय। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि यः सर्वविद्यास्वरूपाङ्काम् शारदां प्रणमाम्यहम्। शारदां प्रणमाम्यहम्।